जाते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वा यद्यत् कर्म करोमि तत्तदखिलं भूतवाराधनम् करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधं विहितमविहितं वा सर्वमेतत्क्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो ॐकारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ॐकाराय नमो नमः दृष्ट्वा द्वादशलिङ्गानि नरो यत्फलमश्नुते तत्फलं सतथा प्रोक्तं देव देव महादेव प्रलयोत्पत्तिकारकम् गृहाणार्घ्यमिमं देवं कृपां कृत्वा वयं भुवे नमस्तुभ्यं ब्रह्मणे मिततेजसे नमोऽस्तु ते श्रियानन्दं दयां कुरु ममो नमः पार्वतीपतये हर हर महादे श्रीकपालेश्वर महा जय त्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरम् नानारत्नविभूषितं मृगमदाङ्कितं चन्दनम् जातिचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते सौवर्णेनवरत्नखण्डरचिते पात्रे घृतं पायसं भक्षं पञ्चविधं पयोदधियुतं रम्भाफलम् पानकम् शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्वलम् ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकरो छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलम् वीणाभेरिमृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गं प्रणतिस्तुतिर्बहुविधायेतत्समस्तम् सङ्कल्पेन समर्पितं तव विभो आत्मा त्वं गिरिजामतिः सहचरः प्राणः गृहम् पूजा ते विषयोपभोगरचना निद्रासमाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वा कर्म करोमि तत्तदखिलं भूतवाराधनं करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधम् विहितमविहितं वा सर्वमेतत्क्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो ओङ्कारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओङ्काराय नमो नमः दृष्ट्वा द्वादशलिङ्गानि नरो यत्फलमस्नुते तत्फलं सतथा प्रोक्तं श्रीकपालेश्वरदर्शनाय देव, देव महादेव प्रलयोत्पत्तिकारकम् गृहाणार्घ्यमिमं देवं कृपां कृत्वा स्वयं भुवे नमस्तुभ्यं ब्रह्मणे मिततेजसे नमोऽस्तु ते श्रियानन्दं दयां कुरु मम नमः पार्वतीपतये हर हर श्री कपालेश्वर महादेव की जय ैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरम् नानारत्नविभूषितं मृगमदाङ्कितं चन्दनम् जातीचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते कल्पितं सौवर्णेनवरत्नखण्डरचिते पात्रे घृतं पायसम् भक्षं पञ्चविधं पयोदधियुतं रम्भाफलं पानकम् शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्वलम् ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकरो छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलम् वीणाभेरिमृदङ्गकाहलकरा गीतं च नृत्यं तथा साष्टाङ्गं प्रणतिस्तुतिर्बहुविधायैतत्समस्तम् सङ्कल्पेन समर्पितं तव विभो आत्मा त्वं गिरिजा मतिः सहचरः प्राणः शरीरं गृहम् पूजा ते विषयोपभोगरचना निद्रासमाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वा कर्म करोमि तत्तदखिलं भूतवाराधनं करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधम् विहितमविहितं वा सर्वमेतत्क्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो ओङ्कारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैवाय नमो नमः दृष्ट्वा द्वादशलिङ्गानि नरो यत्फलमश्नुते तत्फलं शतधा प्रोक्तं महादेव गृहाणार्घ्यमिमं देवं कृपां कृत्वा स्वयं भुवे नमस्तुभ्यं ब्रह्मणे मिततेजसे नमोऽस्तु ते श्रियानन्दं दयां कुरु मम परे नमः पार्वतीपतये हर हर महादे श्रीकपालेश्वरमहादेवकी जय यत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरम् नानारत्नविभूषितं मृगमदाङ्कितं चन्दनम् जातिचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्षं पञ्चविधं पयोदधियुतं रम्भाफलं पानतम् शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्वलम् मनसा मया विरचितं भक्त्या प्रभो स्वीकरो छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गं प्रणतिस्तुतिर्बहुविधा एतत्समस्तम् सङ्कल्पेन समर्पितं तव विभो आत्मा त्वं गिरिजा मतिः सहचरः प्राणः शरीरं गृहम् पूजा ते विषयोपभोगरचना निद्रासमाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वा कर्म करोमि तत्तदखिलं भूतवाराधनं करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधं विहितमविहितं वा सर्वमेतत्क्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो ओङ्कारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं च ओङ्काराय नमो नमः दृष्ट्वा द्वादशलिङ्गानि नरो यत्फलमश्नुते तत्फलं शतथा प्रोक्तं श्रीकपालेश्वरदर्शनाय देव, देव महादेव प्रलयोत्पत्तिकारकम् गृहाणार्घ्यमिमं देवं कृपां कृत्वा स्वयं भुवे नमस्तुभ्यं ब्रह्मणे विततेजसे नमोऽस्तु ते श्रियानन्दं दयां कुरु मम परे नमः पार्वतीपतये हर हर महादे श्रीकपालेश्वरमहादेव रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरम् नानारत्नविभूषितं मृगमदाङ्कितं चन्दनम् जातिचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्षं पञ्चविधं पयोदधियुतं रम्भाफलं पानकम् शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलम् ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकरो छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलम् वीणाभेरिमृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गं प्रणतिस्तुतिर्बहुविधायैतत्समस्तम् सङ्कल्पेन समर्पितं तव विभो आत्मा त्वं गिरिजा मतिः सहचरः प्राणः गृहम् पूजा ते विषयोपभोगरचना निद्रासमाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वादिरो कर्म करोमि तत्तदखिलं भूतवाराधनं करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधम् विहितमविहितं वा क्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो ओङ्कारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चेद् ओङ्काराय नमो नमः दृष्ट्वा द्वादशलिङ्गानि नरो यत्फलमश्नुते तत्फलं सतथा प्रोक्तं श्रीकपालेश्वरदर्शनाय देव, देव महादेव प्रलयोत्पत्तिकारकम् गृहाणार्घ्यमिमं देवं कृपां कृत्वा स्वयं भुवे नमस्तुभ्यं ब्रह्मणे मिततेजसे नमोऽस्तु ते श्रियानन्दं दयां कुरु मम परे नमः पार्वतीपतये हर हर महा श्रीकपालेश्वरमहादेवकी जय रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरम् नानारत्नविभूषितं मृगमदाङ्कितं चन्दनम् जातिचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते सौवर्णेनवरत्नखण्डरचिते पात्रे घृतं पायसं भक्षं पञ्चविधं पयोदधियुतं रम्भाफलम् पानकम् शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलम् ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकरो छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकाहलकला च नृत्यं तथा साष्टाङ्गं प्रणतिस्तुतिर्बहुविधा एतत्समस्तं मया सङ्कल्पेन समर्पितं तव विभो आत्मा त्वं गिरिजा मतिः सहचरः प्राणः गृहम् पूजा ते विषयोपभोगरचना निद्रासमाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वादिरो कर्म करोमि तत्तदखिलं भूतवाराधनं करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधम् विहितमविहितं वा सर्वमेतत्क्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो ओङ्कारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिन कामदं मोक्षदं चेत् ओङ्काराय नमो नमः दृष्ट्वा द्वादशलिङ्गानि नरो यत्फलमश्नुते तत्फलं सतथा प्रोक्तं श्रीकपालेश्वरदर्शनाय देव, देव महादेव प्रलयोत्पत्तिकारकम् गृहाख्यमीम देव कृपा कृवा स्वयं भुवे नमस्तुभ्यं ब्रह्मणे मिततेजसे नमोस्तुते ते श्रीयानंतं दयां कुरु ममो हरि नमः पार्वती पतये हर हर महा श्रीकपालेश्वरमहादेवकी जय रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरम् नानारत्नविभूषितं मृगमदाताङ्कितं चन्दनम् जातिचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते सौवर्णेनवरत्नखण्डरचिते पात्रे घृतं पायसम् भक्षं पञ्चविधं पयोदधियुतम् रम्भाफलम् पानकम् शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलम् ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकरो छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलम् वीणाभेरिमृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गं प्रणतिस्तुतिर्बहुविधा एतत्समस्तम् सङ्कल्पेन समर्पितं तव विभो आत्मा त्वं गिरिजा मतिः सहचरः प्राणः गृहम् पूजा ते विषयोपभोगरचना निद्रासमाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वा यदि यद करे